अयोध्यापुरनेतारम् मिथिलापुरनायिकाम् राघवाणामलङ्कारम् वैदेहानामलङ्क्रियाम् प्रभूणाम् कुलदीपम् च निमीनाम् कुलदीपिकाम् सूर्यवंशसमुद्भूतम् सोमवंशसमुद्भवाम् पुत्रम् दशरथस्याद्यम् पुत्रीम् जनकभूपतेः वसिष्ठानुमताचारम् शतानन्दमतानुकम् कौसल्यागर्भसम्भूतम् वेदिगर्भोदिताम् स्वयम् पुण्डरीकविशालाक्षम् स्फुरदीन्दिवरेक्षणम् चन्द्रकान्ताननाम् भोजम् चन्द्रबिम्बोपमाननाम् मत्तमातङ्गगामनम् मत्तहंसवधूगताम् चन्द्रनार्दभुजाम् मध्याम् कुङ्कुमार्दकुतस्थलीम् चापाम् लकृतहस्ताम् जाम् पद्मालङ्कृतपाणिकाम् शरणागतगोप्तारम् प्रणिपातप्रसादिकाम् कालमेघनिभम् रामम् वात्सस्तरसमप्रभाम् दिव्यसिंहासनासीनम् दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणकटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवाम् प्रणमाम्यहम् भजाद्यन्तः कृतार्थताम् अनेन स्तौति यस्तुत्यम् रामम् सीता च भक्तितः तस्य तौ तनुताम् पुण्याः सम्पदः सकलार्थदाः एवम् श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतम् हनुमता पुण्यम् स्तोत्रम् सद्यो विमुक्तितम् यः पठेत् प्रातरुत्थाय सर्वान् कामानवाप्नुयात्।